देवी प्रथमं नाम द्वितीयममृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्ततं तु वरारोहा अष्टमं हरिवल्लभा नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मी स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम्। द्विमासं सर्वकार्येषु।